अथ पञ्चमः सर्गः। ततश्च मध्यं गतमंशुमन्तं ज्योत्स्नावितानं महदुद्वमन्तं ददश्च धीमान् दिवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेधयन्तं भूतानि सर्वाणि विराजयन्तं ददर्श सीतांशुमथाभियान्तम्। या भातिर्लक्ष्मीर्भुवि मन्दरस्था तथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था रराजसा चारुनिशाकरस्था हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तटाम्बरस्थः। स्थितः ककुद्मानिव तीक्ष्णशृङ्गो महाचलश्वेतैवोच्छशृङ्गः हस्तीव जाम्बो नरबद्धशृङ्गो रराजचन्द्रपरिपूर्णशृङ्गः विनष्टसीताम्बुतुषारपङ्को महाग्रहग्राहविनष्टपङ्कः प्रकाशलक्ष्माशयनिर्मलाङ्कः रराजचन्द्रो भगवान् शशाङ्कः। शिलातलं प्राप्य यथा मृगेन्द्रो महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः तथा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदयनष्टदोषः प्रवृत्तरक्षपिशिताशदोषः रामाभिरामैरचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः। तन्त्रीस्वनाकर्णसुखा प्रवृत्ताः स्वपन्ति नार्यपतिभिः सुवृत्ताः नक्तंश्चराश्चापि तथा प्रवृत्ताः विहेतुमत्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि रथाश्वभद्रासनसङ्कुलानि वीरस्त्रिया चापि समाकुलानि ददर्श धीमान् सकपिकुलानि। परस्परं चाधिकमाक्षिपन्ति भुजांश्च पीनानधिकं विक्षिपन्ति मत्र प्रलापानधिकं क्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वंक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति। ददर्श कान्ताश्च समालभन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धा पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः। रराजवीरश्च विनिश्वसद्भिः। ह्रदो भुजङ्गैर्वनिश्वसद्भिः। बुद्धिप्रधानान् रुचिराभिधानान् संश्रद्धधानान् जगतप्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुरि यातुधानान् ननन्द दृष्ट्वा स च तान् सुरूपान् नानागुणान् आत्मगुणानुरूपान् विद्योतमानान् स तदानुरूपान् ददर्श कांश्चिच्च पुनर्विरूपान्। ततो वरार्हाः सुशुद्धभावाः तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावाः ददर्श तारा इव सुप्रभावाः या ज्वलन्ति स्त्रपयोपगूढाः निशीथकाले रमणोपगूढाः ददर्श काश्चित् प्रमथोपगूढाः यथा विहङ्गाः कुसुमोपगूढाः। अन्या पुनर्हर्म्यतलोपविष्टाः तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तृप्रिया धर्मपरानिविष्टाः ददर्श धीमान् मदनाभिविष्टाः अप्रावृता काञ्चनराजिवर्णाः काश्चित् परार्धाश्चपनीयवर्णाः पुनश्च काश्चिच्च च लक्ष्मवर्णाः काष्ठप्रहीणा रुचिराङ्गवर्णाः। ततः प्रियान् प्राप्य मनोभिरामाः सुप्रीतियुक्ताः प्रसमीक्ष्य रामाः गृहेषु रुष्टाः परमाभिरामाः हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः वक्राक्षिपक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्शमालाः शतह्रदानामिव चारुमालाः। न त्वेव सीतां परमाभिजातां पथि स्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददश्च तन्वीं मनसाभिजातां सनातने वर्त्मनि सन्निविष्टां रामेक्षणां ताममदनाभिविष्टां भर्तुर्मनःश्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टाम्। उष्णादितां सानुसृतास्त्रकण्ठीं पुरावरार्होत्तमनिष्ककण्ठीं सुजातपक्ष्मामविरक्तकण्ठीं वने प्रवृत्तामिव नीलकण्ठीम् अव्यक्तरेखामिव चन्द्ररेखां पांसुप्रदिग्धामिव हेमरेखां क्षतप्ररूढामिव बाणरेखां वायुप्रभिन्नामिव मेघरेखाम्। सीतामपश्यन् मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखाभिहतशिरस्य प्लवङ्गमो मन्द इवाचिरस्य। इत्यार्षे श्रीमद्रामायणे वाल्मीकीय आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः।